सौख्यम ओम शिंच मे मयश्च मे व्यंच मे नु कामश्च मे सोमनसश्च मे भद्रंच मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणंच मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वंच मे महश्च मे संविच्च मे ज्ञात्रंच मे सोश्च मे वसोश्च मे क्षीरंच मे लयश्च मरुतंच मे मृतंच मे यक्ष्मंच मे नामयश्च मे जीवातुश्च दीर्घायुत्वंच मे न मित्रंच मे भयंच मे सुखंच मे शयनंच मे सोषा च मे सुदिनंच मे। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उतोद इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः याद इष शिवतमा शिवं बभूवते तनुः शिवाशरव्या यातवतया नो रुद्रमुडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिजागशीः यामिषङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंषेः पुरुषं जगत् शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अद्य वोचदधिवक्ता प्रथमो देव्योऽभिषक् एकश्च सर्वान् जम्पयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुहेड ईमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदहार्यः उतैनं विश्वा भूतानि सदृष्टा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोज्याम् याश्च ते हस्त इषवः पराता भगवो वपा अवतत्यधनुस्त्वगुं सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विद्यं धनः कपर्दिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतर्मे धृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतत्त्वमयक्ष्मया परिभुजा अस्त्वायुधायाना तताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मिन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय ऋषीमते पथीनां पतये नमो नमो बभ्रुषाय विद्याधि पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सोताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवत्कृत यौषधीनां पतये नमो नम उच्चै घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नभीताय सत्त्वनां पतये नमः अनायुनि व्याधिनीनां पतये नमो नमः ककुभाय शङ्गिणे स्तेनानां पतये
नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्रकादिभ्यो जिघागुंसभ्यो मुष्णदां पतये नमो नमो सिमभ्यो तञ्चरभ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमभ्यो धन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो आयश्चभ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आशीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो ऋषिभ्यो धन्वकृभ्यश्च वो नमो नमो मृगजुभ्यश्वरिभ्यश्च वो नमो स्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च नमो मेढृष्टमाय चेषुमते च नमो खरस्वाय च वामनाय च नमो भ्राते परिशीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च गिराय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्ध्याय च वस्वन्याय नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय नमो जघन्याय च बुद्धियाय च नमः शोभ्याय च प्रतिसर्याय च नमो क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च शुरधाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्मिने कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे तेषु धिमते च नमस्ते स्नेजवेशायुधिने च नमः स्वायुधाय सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीट्याय च नमः सूद्याय सरस्याय च नमो नाद्याय च वैशन्ताय नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च वेश्म्याय च नमो वास्तव्याय च वास्तुपाय च सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय
शम्भवाय नमः शम्भवे च मयो नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽस्याय च कूल्याय च नमः आर्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च नमः षष्ठ्याय च फेन्याय च नमः श्रीगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः किंशिराय च क्षयणाय च नमः कवर्धिने तुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गिरेत्याय नमः काट्याय च गह्वरेष्टाय च नमो प्रवय्याय च निवेश्याय च नमः पागुंसव्याय च सृष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च शूर्व्याय च नमः पर्ण्याय च पर्णसत्याय नमोपगुरमाणाय चाभिघ्नते च नमः खिदते च प्रखिदते च नमो मक्षिणिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्वत्केभ्यो नमः विर्हतेभ्यो नमः मीवत्केभ्यः द्रापे अंधसस्पते दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममते या ते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी त्वया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रभरामहे मतिम् यदा नश्यमशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्च मनुराजजे पिता तदस्यामतवरुद्रप्रणीतौ महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानोवधेः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनजे मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिच देव ब्रोक्यधाजनः शर्म यच्छद्विपरुहाः स्तुहि श्रुतङ्गर्तसदञ्जुवानं मृगन्न भेममुपहतृमुग्रम् मृडाजरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेटस्य दुर्मतिरघायोः अवस्थिरा मघवध्यस्तनुष्वमेध्वस्तोकायतनयाय मृडय तम शिवो नः सुमना भव परमे वृक्षायुधं निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विगिरिदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषां सहस्रयोजने वसन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चिदिकण्ठाः सर्वाधः क्षमाचराः नीलग्रीवाश्चिदिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकाशः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रे पिबतो जनान् ये पथां पथि रक्षयैलवृथा यव्युधः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजने वसन्वानि तन्मसि
नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राची दश दक्षिणा दश प्रदीचे दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्मो नो द्वेष्टितं भोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु तमुष्टुहयत्सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे सौमनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमयुतं पाशामृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिर्शिरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे स्थानि च मे परोगोषि च मे शरीराणि च मे ज्येष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसिश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुतं च मे धं च मरुद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सुमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे शेरं च मे लयश्च मरुतं च मे मृतं च मे यक्ष्मं च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सोषा च मे सुदिनं च मे ऊर्च मे सोनृदा च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे शपेदिश्च मे कृजिश्च मे वृष्टिश्च मे जैत्रं च रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षुतिश्च कूयवाश्च मे अन्नं च मे क्षुश्च मे व्रीहयश्च मे जवाश्च मे माशाश्च मे तिलाश्च मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च प्रियंगवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे
अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शेषं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे विरुधश्च म औषधयश्च मे कृष्टपत्यं च मे कृष्टपत्यं च ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे वसुज मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च म एमश्च म इदिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंसश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागुंसश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रहणश्च मे वैश्वदेवश्च ध्रुवश्च मे वैश्वानरश्च म अर्धग्राश्च मे दिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च औष्णश्च मे वात्मीवतश्च मे हार्योजनश्च मे युग्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णयाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृक्ष म आधवनीयश्च म आग्नेयद्रं हविर्धानं च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पजताश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे शक्वरी रङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्ता वृक्ष मे साम च मे स्तोमश्च मे युधिश्च मे दीक्षा च मे तपश्च मे अतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रियविश्च मे त्रियवी च मे जित्यवाच्च मे जित्यौहे च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च म उक्षा च मे वशा च म ऋषभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामुपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे द्वादश्च प्रथमश्च बीजश्च क्रतुश्च ध्रुवश्च मूर्धा च व्यष्णियश्चाञ्जायनश्चान्त्यश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानि सगोषि सद्विश्वे देवा सूक्तवाचः पृथिवीमातर्